नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम् पतोन्पत् पृथोऽस्तु नत्ता पृदुधर्मकर्मडः प्राचीनबर्हिवतौ शतद्रुधौ प्रचेदसो नाम सुचेतसः सुधान् अजिजनत्वत् करुणाङ्गुरानिव पिदुः सिसृक्षानिरदस्य शासनात् भवत्तपस्याविरदा दशापि ते पयोनिधिम् पश्चिममेत्यतत्पडे सरोवरम् सन्दभृशुर्मनोहरम् तदा भवत्तीर्थमिदम् समागतो भवो भवल्सेवकदर्शनामृदक प्रकाशमासाद्य पुरः प्रचेतसाम् उपाधिशत् भक्ततमस्तवस्तवम् स्तवम् जबन्द स्तममी जलान्दरे भवन्दमासे विशदायुधम् समाह बबल् सुखास्वाद रसादमिश्रियान् बभूव कालो मदिमात्र तपोऽभिरेषामधिमात्रवर्दिभिः स यत्नहिंसानिरतोभि पाविदः पितापि तेषाम् नारद प्रदर्शितात्मा भवदात्मदां ययौ कृपाबलेनैव पुरः प्रचेतसाम् प्रकाशमाकाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिः उदञ्जिदद्विरिः प्रच्छेदसाम् तावदयाचतामपि त्वमेव कारुण्यभराद्वरा नदाः भवद्विचिन्तापि शिवाय देहिनाम् भवत्वसौ रुद्रनुतिच्चतामधा अवाप्यकान्दाम् तनयाम् महीरुहाम् रमध्वम् दशलक्षवल्सरीम् सुदोस्तु दक्षो ननु तत्क्षणाच्छ माम् प्रयास्य दे दीनखतो तान् ततच्च ते भूतलरोदिनस्तरून् दहन्दो द्रुमै च दत्ताम् तनयामवाप्यताम् तु दुःखकालम् सुखिनोभिरेमिरे अवाप्यदक्षम् च सुतम् कृता द्वराखा प्रचेतसो नारदलब्धयादिया अवापुरानन्दपदम् तदा विदः त्वमीश माम् नारायणा अखिलगुरो भगवन् नमस्ते हरे कृष्णा गुर्वायुरप्पा नारायण नारायण नारायण